क्षयद्वीराजप्रभरामहे मतिम् यथा नः समसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनामयस्कृति क्षयद्वीराय नमसा विधेमते यक्षञ्जयोश्च मनुराय च पिता तदस्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भगम् मानमुक्षन्दमुतमानमुक्षितम् मानो वधेः पितरम् नोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो घोषमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुदपूर्षघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव भ्रोग्यथा च नः शर्म यच्छद्विवर्हाः स्तुहि श्रुतम् गर्तसदम् युवानम् मृगन्न भीममुपहद्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरगायोः अवस्थिरा मघवध्यस्तनुष्वमेध्वस्तोकायतनजाय मृडजा मेढुष्टमशिवतमशिवो नः सुमना भवा परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकीर्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतजोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुपाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्वसि अस्मिन् महत्यर्णवेन्दरिक्षे भवा अधि नीलग्रीवाश्चिदिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्चिदिकण्ठादिवगुं रुद्रा उपस्तिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलवृतायव्युधः ये तीर्थानि प्रचरन्ति सृगावन्दो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं मातो वर्षमिषभा तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोद्भास्तेभ्यो नमस्ते नो मृडयन्तु ते यं भीष्मो यश्च नोद्वेष्टितं भोजम्भे दधामि सुगन्धिं पुष्टिवर्धनम् अग्नौ यो अप्सुजवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रभयुतं वासा मृत्यो मध्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मामिषान्तकः तेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि।
शान्तिः शान्तिः शान्तिः